नमो नमः। मम नाम गणेशः। टेनेसी राज्ये नॉक्सविल् नगरे वसामि। संस्कृतभारत्याः युवगणस्य कार्यकर्ता अस्मि। सर्वेभ्यः विश्वसंस्कृतदिनस्य शुभाशयाः। संस्कृतसप्ताहस्य आचरणस्य अङ्गत्वेन अद्य युवगणस्य कार्यक्रमः। प्रथमम् ओङ्कारम् उक्त्वा कार्यक्रमस्य आरम्भः भवति। यूनिवर्सिटी ऑफ टेक्सास ऑस्टिन विश्वविद्यालयस्य छात्रः उज्ज्वलः ओङ्कारं वदिष्यति। ओ ओ नमस्ते। नमस्कारः। मम नाम श्रीविद्या। अहमिदानीं ध्येयमन्त्रं वदामि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्तिसमन्वितम्। धन्यवादः। गीतं गीतवत्यै श्रेयायै ध्येयमन्त्रम् उक्तवत्यै श्रीविद्यायै च धन्यवादाः। अद्यतन युवगणस्य कार्यक्रमः कैम्पस् संस्कृतं नेटवर्क अभियानम् अधिकृत्य अस्ति। अमेरिका देशस्य सर्वेषु मुख्यविश्वविद्यालयेषु कैम्पस् संस्कृतम् इति छात्रगणानां संस्थापनं, यूनां मिलित्वा संस्कृतपठनं, संस्कृतकार्यक्रमाणाम् आयोजनं च अस्माकम् उद्देशाः। अमेरिकादेशस्य अनेकेषु विश्वविद्यालयेषु इदानीं बहवः संस्कृतज्ञाः युवानः सन्ति। ते विश्वविद्यालयस्य अभ्यासं सम्यक् कुर्वन्तः संस्कृतपठनम् अपि अनुवर्तयितुम् इच्छन्ति। एते छात्राः संस्कृतेन सम्यक् सम्भाषन्ते। ते पाठयितुम् अपि समर्थाः। अन्यान् छात्रान् अपि संस्कृतं पाठयितुम् इच्छन्ति। अद्य वयं केषाञ्चन विश्वविद्यालयछात्राणां परिचयं प्राप्नुमः। तेषां संस्कृतपठनस्य अनुभवः, विश्वविद्यालये कीदृशं संस्कृतकार्यं कर्तुमिच्छन्ति इत्यादि विषयेषु अद्य चर्चा भविष्यति। आगच्छन्तु, युवभिः सह सम्भाषणं कुर्मः। नमस्ते। भवत्याः नाम किं? परिचयं कृपया वदतु। मम नाम निखिला अलवर्ति। भवती कुत्र पठति? अहम् ओहायो स्टेट् विश्वविद्यालये पठामि। उत्तमं। भवती कदा आरभ्य संस्कृतं पठति? अहं 2019 तः संस्कृतं पठामि। उत्तमं। कथं परिचयः जातः? साफल् द्वारा वा केन्द्रपठनाद्वारा वा? साफल् द्वारा एव। उत्तमम् उत्तमम्। भवत्याः जीवने संस्कृतस्य, संस्कृतभारत्याः च महत्त्वं किम्? Sanskritam helped me connect to my Indian roots and made me understand Indian culture better, because growing up here, I didn't have very much Indian influences. And Samskrita Bharati was really instrumental in introducing Sanskritam to me. उत्तमम्। तत्र
ओहायो स्टेट् विश्वविद्यालये संस्कृतपठनं भवति वा? इदानीम् ओहायो स्टेट् मध्ये नास्ति। तत्र भवती सदृशाः साफल् छात्राः साफल् स्नातकाः पठन्ति वा ओहायो स्टेट् विश्वविद्यालये? पठन्ति चेत् अहं न जानामि। एवं किम्? अस्तु। तर्हि किमर्थं क्याम्पस् संस्कृतं भवत्याः अभिप्राये क्याम्पस् विश्वविद्यालयेषु संस्कृतपठनं किमर्थम् आवश्यकम्? I think as a college students, it's not very easy to know how to learn Sanskritam and what resources are available. So I think Campus Sanskritam would provide a good opportunity for students to start learning Sanskritam and get involved and learn how they can keep learning. Uttamam. Now, you are going to lead the efforts in Ohio State for Campus Sanskritam. So what is your vision for Campus Sanskritam at Ohio State? I want Campus Sanskritam to be a place where students can come together, like-minded individuals, and be able to learn Sanskritam comfortably and get answers to any questions they have, and also learn about resources that are available to them for future learning. Tamam. Do you have any events planned at Ohio State for this semester? Not yet, but they're in progress. Uttamam. Would you like to invite anyone watching this from who is going to Ohio State this fall, or who is already a student there to connect with you? Yes, anyone who is interested is definitely welcome to join. Right. So I welcome everyone who is a student at Ohio State to contact Nikhila, who is the lead of Campus Sanskritam at Ohio State. धन्यवादः निखिले अत्र आगत्य क्याम्पस् संस्कृतविषये ओहायो स्टेट् विश्वविद्यालये किं कार्यं कुर्मः तस्मिन् विषये च भवती अत्र उक्तवती महान् सन्तोषः धन्यवादः धन्यवादः महोदय अहमपि आनन्दिता अस्मि उत्तमम् जयतु संस्कृतं विश्वपोषकम् नमस्ते नमस्ते ओहायो स्टेट् विश्वविद्यालयतः निखिलया सह सम्भाषणं कृत्वा महान् सन्तोषः जातः इदानीं मया सह 5 छात्राः सन्ति भिन्न विश्वविद्यालयेभ्यः अमेरिका देशात् ते आगताः तेषां परिचयं वयं इदानीं प्राप्नुमः प्रथमं नीवा भवती आगच्छतु नमस्ते मम नाम निवा अहं यूनिवर्सिटी ऑफ मेरिलैंड विश्वविद्यालये द्वितीयवर्षं गमिष्यामि अहं तु 10 वर्षेभ्यः पूर्वं मम बालकेन्द्रे संस्कृतपठनम् आरब्धवती तदनन्तरं साफल् कृत्वा इदानीम् अहं विश्वविद्यालये अस्मि अस्माकं विश्वविद्यालये तु अनेके साफल् स्नातकाः सन्ति एव अनेके फैकल्टी मेंबर्स अपि सन्ति ये संस्कृतं पठितवन्तः अथवा संस्कृतभारत्या सह तेषां परिचयः आसीत् पूर्वम् इदानीं तु पूर्वं CSN इति क्लब् अपि आसीत् किन्तु इदानीं नास्ति अतः वयम् इदानीं तत् आरब्धुम् इष्टवन्तः अपि च संस्कृतकार्यं प्रचलतु इत्येव सङ्कल्पः नमस्ते यशवन्त् नमस्ते अहं यशवन्तः अस्मि अहं रट्गर्स् विश्वविद्यालये न्यूजर्सी राज्ये रट्गर्स् विश्वविद्यालये द्वितीयवर्षं गमिष्यामि अहमपि 10 वर्षेभ्यः पूर्वम् आरब्धवान् संस्कृतपठनम् अस्माकं रट्गर्स् विश्वविद्यालये अपि CSN इति अस्ति पूर्वं किन्तु इदानीं न चलति सो तदर्थं पुनः तत्
चलनं करणीयम् नमस्ते श्रेये नमस्ते मम नाम श्रेया अहम् अष्टमे वर्गेतः अष्टमे वर्गे क्षम्यताम् अहं संस्कृतपठनम् आरम्भं कृतवती अहम् इदानीं जार्जिया टेक् विश्वविद्यालये पठन्ती अस्मि अहं तृतीयं वर्षं गमिष्यामि अस्माकं विश्वविद्यालये संस्कृतपठनं भवति प्रतिवारं CSN हिन्दू युवा द्वारा प्रतिवारम् एकः वर्गः भवति नमस्ते उज्ज्वलः नमस्कारः मम नाम उज्ज्वलः अहम् इदानीं यूनिवर्सिटी ऑफ टेक्सास एट ऑस्टिन विश्वविद्यालये PhD पठामि अहम् इदानीं द्वितीयवर्षे गमिष्यामि अहं सूक्ष्माणुजीवशास्त्र पठामि इदानीम् so I started with Sanskrita Bharati. That was my first parichaya to Sanskritam in 2020 during COVID times, and for the past 4 years I have had some exposure to Sanskritam and have slowly been learning. And in my university there is currently no Sanskritam club, but I would like to start a conversational Sanskritam club with the help of Hindu Yuva and other such organizations. So with their help, I will start a conversational Sanskritam club where we emphasize day-to-day usage of Sanskritam. Namaste, Srividya. Namaste, mama nama Srividya. Aham University of California, San Diego Vishwavidyalaye त्रयः वर्षे पठामि. Aham 2013 तः संस्कृतं पठामि मम कुटुम्बे सह अडल्ट् L1 कक्षा मध्ये अहं हाई स्कूल साफल मध्ये अपि पठितवती सैन डिएगो नगरे अहं बालप्रौढा कक्षाद्वयं पठितवती मम विश्वविद्यालये संस्कृतं क्लब् इतोपि नास्ति किन्तु संस्कृतं भारत्याः कक्षाः सन्ति. My intention is to also create a conversational club, partnering with Hindu Yuva, also discussing Subhashitani Kavyaha. Sure. उत्तमं सर्वेषां परिचयं प्राप्य सन्तोषः इदानीम् अग्रे सरामः किञ्चित् चर्चां कुर्मः तस्मिन् विषये अस्तु अहमेव वदामि संस्कृतविषये तु आसक्तिः किमर्थम् आगतम् इत्युक्ते तत्र बालकाः बहवः सन्ति यदा अहं संस्कृत कक्षार्थं गतवान् तदा बालकाः बहवः सन्ति श्लोकपठनं नो चेत् यदा कान्सेप्ट्स् इत्यादिकम् इंट्रोडक्शन् भवति तदा काम्पिटिशन् रूपेण आसीत् इत्युक्ते अहं शीघ्रम् अहमेव श्लोकस्य स्मरणं करोमि इत्युक्ते it was like a game essentially it was very fun in that way किन्तु यदा अहं किञ्चित् इत्युक्ते वयः अधिकः अभवत् तदा things it's somewhat changed. I actually felt a little more, there was a little more profundity in learning Sanskritam in the sense that I was able to understand shlokas, some shlokas, not all shlokas, but some shlokas much better. There was actually some kind of meaning behind any puja I was doing, something like that. Before you don't understand what you're doing, or when you're doing a puja, when you don't understand it just seems rather boring. But as soon as you actually do understand, there's a meaning behind it, so you don't get as bored, I guess.
सत्यम् इदानीम् अहमपि तत्र मन्दिरे वा कुत्रचित् यागः भवति चेत् पण्डितस्य वचनानि सर्वाणि मया अवगम्यते अन्येषामपि तथा श्रेये वदतु। अपि च मम अभिरुचिः अस्ति कर्णाटकसङ्गीतं तत्र अधिकानि गीतानि संस्कृतभाषायां सन्ति अहं संस्कृतं किञ्चित् जानामि चेत् अहं स्वयमेव अर्थं ज्ञातुं शक्नोमि अतः अहं भावेन सम्यक् गातुं शक्नोमि यतः कर्णाटकसङ्गीते भावं विषयमस्ति अहमपि तस्मिन् विषये अङ्गीकरोमि यदा कर्णाटकसङ्गीतं गायामः यथा भवती उक्तवती भावः अति मुख्यः अस्ति तदनन्तरं रचयितॄणां तत्र जीनियस् अपि भवति तेषां लिरिक्स् कथं ते रचितवन्तः गीतं तदपि इदानीम् अहं श्लाघितुं शक्नोमि कियत् सुन्दररूपेण ते कृतवन्तः इति अपि च रागमपि तत् यथा ते योजितवन्तः गीतेषु तदपि अहं श्लाघितुं शक्नोमि किमर्थम् एवं कुर्वन्ति चेत् एषः रसः आगच्छति सो एवम् इमोशन्स् भवितुम् अर्हन्ति तदपि इदानीम् अहं ज्ञातुं शक्नोमि अपि च इदानीं तु अहं संस्कृतं टूल् रूपेण उपयोगं करोमि सर्वेषु यत्र कुत्रापि अहम् उपयोगं कर्तुं शक्नोमि तत्र अहं संस्कृतम् आनयामि सो यथा गीतं यथा यशवन्तः उक्तवान् पूजासु तत्र सर्वम् अवगन्तुं तदपि उत्तमविचारः उज्ज्वल भवान् वेदं पठति इति श्रुतवान् भवतः संस्कृतपठनेन तस्मिन् विषये कः प्रभावः जातः? So for me, when I'm learning Vedam, especially for the first time, I have a book in which all the Vedic mantras are written in Sanskritam. And rather than in English or in any other language, reading it in Sanskritam and being able to learn from my guru, who is following along with the Sanskritam text, has helped me memorize and keep it close to my heart even more. So having that sort of being able to read and write Sanskritam has been very useful. Also when I'm learning, so I'm also learning Bhagavad Gita. And that also is helping me understand a little bit of what Bhagavan is saying, but also remember the shloka. And so being able to read the language and write the language and understand a little bit of the language has come so far in helping all of these different devotional texts and Shruti come close to my heart. So it's been very useful, very important. श्रीविद्ये भवती तु साफल् कृतवती तत्र केन्द्रवर्गेषु अपि पठितवती इति श्रुत्वा महान् सन्तोषः जातः भवत्याः अनुभवः कथम् आसीत् ततः किमपि स्मरणीयः विषयः अस्ति चेत् कृपया तत्र शेर् करोतु अहम् अपि कर्णाटिक् पठामि and सुभाषितानि बहूनि संस्कृतम् अनुवादं कर्तुं बहु सुलभः आसीत् तदनन्तरं also when I'm learning something new like whether it be in science mathematics संस्कृतं मध्ये सुभाषितं पठामि चेत् अहम् एतस्य पदम् अर्थं किम् एतस्य पदस्य धातु किम् it's given me a kind of like a foundation and a format to learn something new like what is the root of this concept how does this work or who named it why did they name it like this so नूतनविषयं पठामि चेत् अहम् एतत् this kind of like format I apply it to different places as well. उत्तमः विचारः भवत्या उक्तः तत्र गाढविषयः एव संस्कृतपठनस्य या रीतिः वर्तते तद् विज्ञानपठने अपि उपयोक्तुं शक्यते इति तु महान् उपयोगस्य विषयः तद् बहु सुलभेन पाठयामि अहम् इदानीम् उत्तमम् अन्ये अपि किमपि तत्र पठने अन्यविषयाणां पठने तत्र साहाय्यं भवति वा किमपि अन्येषां वचनम् अस्ति वा अस्मिन् विषये So वदतु okay so for me I also speak Telugu and in Telugu there are a lot of Sanskritam words so learning a little bit of Sanskritam has helped me understand my own Matrabhasha
more. So there's also that connection, which is Sanskritam has given me. I can see Srividya also seems to have the same experience. Ahamapi Telugu Patami. I did the Manabadi program in San Diego, and I was learning Sanskritam simultaneously, so I could use one for the other. Ahamapi Samskrite vadami chet aham Telugu madhye chintayitva tadanantaram Samskrite madhye chintayami. So it's become like kind of like a stepping stone. Both learning Telugu and then applying it to Sanskritam, or learning Sanskritam and applying it to Telugu. Tadanantaram aham manabadi madhye it's similar to Subhashitam. We have Padyalu. So some of them, they were almost like a word for word translation of a Sanskritam Subhashitam. So I was able to make that connection and learn it a lot faster. उत्तमं श्रीमान् श्रीनिवास वरखेडी महोदयस्य अपि सः एव एतदेव वचनम् आसीत् यत् मातृभाषायाः पठनेन संस्कृतपठनं सुलभं भवति, संस्कृतपठनेन मातृभाषा अपि दृढा भवति इति सः अस्मान् बोधितवान् विश्वसंस्कृतदिनस्य कार्यक्रमे। तद् मम स्मरणे आगच्छति। उत्तम। यशवन्त, भवता किमपि उच्यते? तदेव विषयं तस्मिन् विषये एव अहं वक्तुम् इष्टवान्। अहमपि तेलुगुभाषायां तु बहूनि संस्कृतपदानि सन्ति, यथा उज्ज्वलः उक्तवान् तदेव अहमपि वक्तुम् इष्टवान्। अहं वक्तुमिच्छामि, मम गृहे तु भाषाद्वयं वर्तते। तमिळ् इति मम अम्बायाः मातृभाषा, तेलुगु मम जनकस्य मातृभाषा। अतः एव अहं संस्कृतस्य पठनम् आरब्धवती। किन्तु इदानीं संस्कृतं तु इतोपि दृढम् अस्ति मम मनसि। अतः यदा अहं तमिळ् भाषा सम्यक् जानामि, किन्तु तेलुगु भाषां तथा न जानामि। अतः गतवर्षे अहं तेलुगु पठितवती, स्वयं पठितवती। तदा अहम् एतत् श्रेयया सह चर्चां कृतवती पूर्वं, किन्तु तत् लेखितुम् अहं संस्कृतं प्रथमं लिखित्वा तदनन्तरम् अहं तेलुगु भाषायां लिखितवती। अपि च तत्र ए इति भवति, तत्र अहं संस्कृते ए लिखित्वा तत्र प्लुतः स्वरः इति अहं लिखितवती। तथा अहं पठितवती तेलुगु लिपि। इदानीमपि मम वोकाब्युलरी संस्कृतभाषायाम् अस्ति, किन्तु तेलुगुभाषायां यदा कदापि अहं संस्कृतपदानि उपयोगं करोमि, मम बान्धवाः वदन्ति, "Oh, you know more Telugu than I do." तथा अहं तथा सन्तोषम् अनुभवामि। निश्चयेन संस्कृतप्रयोगेण मातृभाषा प्रौढाभाषा इव सर्वेषां प्रतीतिः भवति। अस्तु, उत्तमविचारान् भवन्तः सर्वे प्रकटितवन्तः। इदानीं कार्यक्रमस्य अग्रिमभागे वयं गच्छामः। अस्तु, इदानीम् अस्माकं विश्वविद्यालयेषु कैम्पस् संस्कृतं नेट्वर्क् इति संस्कृत गणस्य रचनां कथं कर्तुं शक्नुमः, अस्मिन् वर्षे अस्माकं विश्वविद्यालयेषु किं कार्यं वयं कुर्मः इत्यस्मिन् विषये किञ्चित् चिन्तयामः। भवन्तः कृपया स्व अभिप्रायान् वदन्तु। भवन्तः किं चिन्तयन्ति, भवतां योजना का अस्ति, विचारान् अत्र कृपया सूचयन्तु। नीवे, भवती वदति वा प्रथमम्? अस्तु, अस्माकं विद्यालये तु प्रथमं वयं वर्गान् आरब्धुम् इच्छामः। प्रथमस्तरः वर्गः भवतु, सम्भाषणवर्गः भवतु। तदनन्तरं वयं we want to say that Sanskritam is a tool that you can use in multiple disciplines. So प्रायः एकस्मिन् सप्ताहे वा अथवा एकस्मिन् मासे एव भवतु, वयं प्रायः संस्कृतं, like immersion in संस्कृतं तथा कुर्मः। संस्कृतस्य प्रयोगः अन्येषु
विषयेषु इति किमपि कर्तुम् इच्छामः यथा गणितशास्त्रे विज्ञानशास्त्रे तथा अनेके सन्ति अस्माकं पुस्तकानि अपि सन्ति खलु Pride of India Science and Sanskrit तथा तद् उपयुज्य वयमपि किञ्चित् तस्य विमर्शनं कुर्मः संस्कृतस्य विषये प्रायः अन्येषां जनानाम् अपि आसक्तिः वर्धेत तदेव इदानीं वयं कर्तुम् इच्छामः अस्मिन् सेमेस्टर् मध्ये अथवा अस्मिन् वर्षे एव पश्यामः कथं भवति इति तत्र जनानाम् अवगमनाय तत्र प्रचारार्थं किमपि क्रियते किं यूनिवर्सिटी आफ् मेरिलेण्ड् मध्ये? प्रचारार्थं तु अस्माकं क्लब् फेर्स् भवन्ति प्रति सेमेस्टर् तस्मिन् वयं किमपि प्रदर्शयितुम् इच्छामः प्रथमं प्रायः ट्राइफोल् तथा भवति प्रायः मुद्रणं दृश्यमुद्रणम् अपि कर्तुं शक्नुमः तदपि वयं कर्तुम् इच्छामः प्रदर्शयितुम् अस्माकं हिन्दुयुवा इदानीं नास्ति किन्तु हिन्दू स्टूडेण्ट् कौन्सिल् इति अस्ति तत्रापि किञ्चित् प्रचारं कर्तुं शक्नुमः स्पेण्ड् अ डे इन् संस्कृतं श्रावणपूर्णिमा अपि अस्माकं विश्वसंस्कृतदिनं श्वः अस्ति तस्मिन् विषये किमपि ते आचरन्ति चेत् वयमपि संस्कृतपठनं कर्तुं शक्नुमः नवरात्रि आगमिष्यति सरस्वती पूजा तत्रापि संस्कृतपठनम् इतोपि अनेके सौत् एशियन् क्लब्स् सन्ति तत्रापि प्रचारं कर्तुं शक्यते अदु अस्मिन् विषये तु श्रेयायाः अनुभवः अस्ति यतः भवतां विश्वविद्यालये इदानीं संस्कृतवर्गः पाठ्यते भवती पाठयति तद्विषये किञ्चित् अनुभवं वदतु अग्रे अस्मिन् वर्षस्य योजनामपि किञ्चित् वदतु गतसंवत्सरे अस्माकं विश्वविद्यालये संस्कृतपठनम् आरम्भं कृतवन्तः इदानीं हिन्दुयुवद्वारा वयं संस्कृतवर्गं चालयामः गतसंवत्सरे एकः वर्गः आसीत् प्रथमस्तरवर्गः अस्मिन् संवत्सरे द्वौ वर्गौ भवतः प्रथमस्तरे अपि च द्वितीयस्तरे वयं सम्भाषणसंस्कृतमेव पठामः अपि च आगामि संवत्सरे किञ्चित् नूतनं विषयमस्ति वयं हिन्दुयुवा मध्ये साधारणतया प्रतिवारं अस्माकं जनरल् बाडी मीटिङ्ग् भवति तत्र अपि अस्मिन् संवत्सरे किञ्चित् संस्कृत लघु लघु वर्क्शाप्स् अथवा किञ्चित् संस्कृतपठनं कुर्मः इति चिन्तनमस्ति यतः किञ्चित् अधिकम् एक्सेसिबल् अस्ति सर्वान् साधु यशवन्त भवतां विश्वविद्यालये नूतनतया कार्यम् आरभते इदानीं भवता काचित् योजना प्राप्ता इति मन्ये वदतु भवान् किं चिन्तयति इत्युक्ते प्रथमं इत्युक्ते फाल् सेमेस्टर् मध्ये इत्युक्ते प्रथमम् इण्ट्रेस्ट् मीटिङ्ग् भवेयुः तदनन्तरं हिन्दुयुवा एतानि सर्वे आर्गनैजेशन्स् द्वारा एव माध्यमेन एव प्रचारं करणीयम् इति चिन्तयामि स्प्रिङ्ग् सेमेस्टर् मध्ये किञ्चित् कक्षायाः आरम्भम् एतानि सर्वाणि करोमि इति चिन्तयामि इत्युक्ते इदानीं तु कार्यः अधिकः न अभवत् किमर्थम् इत्युक्ते सर्वे वेकेशन् मध्ये सन्ति सो तत् करणीयम् किन्तु चिन्तितवान् इत्युक्ते के आगच्छन्ति कति जनाः आगच्छन्ति तस्य आसक्तिः अपि अस्ति वा इति चिन्तयामि इत्युक्ते कक्षार्थं प्रतिवारम् आगच्छति वा इति चिन्तयन् अस्मि सो तदर्थं इण्ट्रेस्ट् फार्म्स् तथा किमपि करणीयम् इदानीं सो आरम्भस्तरे सन्ति कार्ये प्रवृत्तिः भवतु शनैः फलितं भविष्यति श्रीविद्ये भवती वक्तुम् उद्यता अस्ति So currently there's no Sanskritam presence that much at UC San Diego. The Hindu Yuva Club is also kind of struggling to create a presence.
My goal for this year is to gain some of these and first create the platform, website, Instagram, social media, to kind of get people involved, get the students involved, and also in the club, my goal is to not only conversational Sanskritam, but also gain a medium to get these students kind of more focused on Subhashitani, Kavyani, so that they can also learn, discuss about it. संस्कृतभारत्ये वयं पठामः किन्तु चर्चां नास्ति. There's not a lot of like discussion going on, which is what engages students a lot. So those are my goals for the club. And then I think Ganesha Mahodaya mentioned, because I'm a third year, my goal is to also appoint a like continuing member to be a president and principal member of the club. साधु उज्ज्वल भवतः किं चिन्तनमस्ति? Mahodaya. So at UT Austin, we also do not have an established Sanskritam club presence. We have a degree program at UT Austin for Sanskritam, but we would like to have a Sanskritam club to have more of an emphasis on Sanskritam Sambhashana and also immersion. So those are the two goals that we were thinking of when we were thinking of starting a Sanskritam club at UT Austin. So that is our first goal for this year. It's to start a club where we can converse in Sanskrit, learn how to converse in Sanskritam, maybe even read some simple Subhashitani and learn a little bit of literature, but also conversation, how it is useful in day-to-day life. So that is our first goal. And then as well in the future, we can have some people, we have a lot of undergraduates in Hindu Yuva, first and second year students. So if we can get some of them to show some, if they show some interest in leading this club in the future, then they will be the leadership in the future. उत्तमम्. इदानीम् अस्य वर्षस्य कार्यविषये वयं चिन्तितवन्तः. किञ्चित् भवन्तः इदानीं विश्वविद्यालयेषु सम्भाषणसंस्कृतस्य नेतारः. अतः किञ्चित् अग्रे भविष्ये, इत्युक्ते वर्षत्रये संस्कृत क्याम्पस् संस्कृत क्लब् तस्य का स्थितिः भवेत्, कथं तस्य वर्धनं भवेत्, तस्मिन् विषये भवतां चिन्तनानि, योजनाः कृपया वदन्ति वा कोऽपि? अहं वक्तुं शक्नोमि। अस्माकं विश्वविद्यालये तु तत् यथा UT Austin मध्ये अस्ति तथा नास्ति, डिग्री प्रोग्राम् इति नास्ति, किन्तु स्टिक् कोर्सेस् इति अस्ति, इत्युक्ते स्टूडेण्ट् थाट् किमपि अस्ति, स्टूडेण्ट् लेड् प्रोग्राम्स्। अतः प्रायः अग्रिमे वर्षे एव वयम् एतत् कर्तुं शक्नुमः, ये अस्माकं विश्वविद्यालये CSN नयन्ति। वयं तत् स्टिक् कोर्सेस् इति एस्टाब्लिश् कर्तुं शक्नुमः, यत्र वयं यथा CSN मध्ये कुर्मः सम्भाषण कक्ष्याः वयं योजयितुं शक्नुमः। तदनन्तरम् अस्माकं राज्ये, मेरिलेण्ड् राज्ये अस्माकं तु केन्द्रम् अति उत्तमरीत्या अस्ति, अतः प्रायः तत्र पैप्लैन् अपि अस्ति, बालवर्गः, साफो, तदनन्तरम् अनेके जनाः प्रायः अत्र आगच्छेयुः, अत्र UMD मध्ये प्रायः ते अपि एतत् कुर्वन्ति CSN। हिन्दू युवा अस्ति नास्ति तत्र UMD मध्ये, सो यथा शक्तिः ते अपि आगच्छन्ति। उत्तमं। श्रीविद्ये भवती वक्तुम् आरब्धवती, वदतु। So short-term goals, I said before, but long-term wise would be collaboration with other clubs, gaining more members. Bahuni cultural clubs santi UCST मध्ये, dance clubs, Sangeetam clubs. Kintu there's not a lot for the Hindu Yuva program, so my long-term goal would be kind of to like do a joint thing with the Hindu Yuva Club and the Campus Sanskritam network, get more kids to join, and then also pujayaः va festivals va kinchit puja kartum aham ichchami, a more traditional format of celebrating the festivals rather than like, oh, Diwali will do the firecrackers and stuff.
those are some of my long-term goals, to kind of being a more Hindu dharma-based club. जार्जिया टेक् मध्ये तथा किमपि कृतं किल पूजा इत्यादि भवती वदति वा श्रेया? आम् निश्चयेन महोदय। इदानीं हिन्दुयुवा बहु सम्यक् रीत्या अस्ति अस्माकं विश्वविद्यालये। पर्वदिनम् अस्ति चेत् वयं अस्माकं संस्कृतिरीत्या एव वयं सेलिब्रेट् कुर्मः। हिन्दुयुवा मध्ये उत्साहम् अपि जनाः अधिकमेव सन्ति। केम्पस् संस्कृतम् अपि तथा तत् स्थितिम् आगन्तुम् अस्माकम् आशा अस्ति. Like our hope is to have like a thriving Sanskritam community on our campus. अधिकाः छात्राः, अधिकाः शिक्षकाः, and just build that community for everyone. Tamam. Ujjwala and Yashwanta, any thoughts on the future? So in the future, as Shreya and Srividya have said, there's going to be a focus on recruiting more students and growing the presence of the Sanskritam community. We also at UT Austin, we have a lot of cultural clubs, not just in the Yuva, but we have a Bharatanatyam club. We have all these clubs where it would be useful to see how we can collaborate with them, how we can integrate Sanskritam into their activities as well. But also we have not just at UT, in Austin, we have a lot of people who have learned Sanskritam who are capable of writing poetry in Sanskritam, who are capable of giving pravachanani in Sanskritam. So if we can have them also, support the Sanskritam club at UT Austin and support the Sanskritam community at UT Austin, that would also be a very big benefit to the students here, I think. उत्तमविषयः उक्तः भवता। तत्र केन्द्रेण तत्र साहाय्यं करणीयं भवति। केन्द्रजनाः निश्चयेन करिष्यन्ति, पाठनार्थं वा भवतु, पुस्तकानां कृते वा भवतु। तत्र केन्द्रकार्यकर्तारः सर्वदा सर्वत्र उद्यताः। यशवन्त, भवतः स्थाने अपि न्यूजर्सी मध्ये तु अस्माकं स्थानीयकेन्द्रः बहु दृढः अस्ति। तर्हि भवतः विश्वविद्यालये कार्यं कर्तुं बहु अवकाशः वर्तते। आम्, अवकाशः वर्तते। अपि च छात्राः अपि बहवः सन्ति। इत्युक्ते संस्कृतस्य आसक्तिः अस्ति इति चिन्तयामि। सो तदर्थमेव किञ्चित् कक्ष्यायाः आरम्भः प्रथमं तदस्ति। द्वितीयविषयमपि अस्ति इण्ट्रेस्ट्, इत्युक्ते ये नूतनाः सन्ति, किमर्थं संस्कृतं पठनीयम्, एतानि इवेण्ट्स् अपि सेमेस्टर् करणीयम् इति चिन्तयामि। सो समर्थः अपि, इत्युक्ते अहं in 3 years I won't be there. So समर्थः अपि स्वीकरणीयम्। समर्थः वा समर्था वा क्लब् अपि स्वीकृत्य 4 वर्षाणि यावत् करणीयम्। So yeah. आम्, निश्चयेन नूतनजनान् योजयतु, तेन कार्यम् अपि अधिकं भवति, कर्तुं शक्नुमः। उत्तमः विषयः अस्माभिः चर्चितः। कैम्पस् संस्कृतं सर्वत्र सर्वेषु विश्वविद्यालयेषु वर्धताम् इति प्रार्थनया वयम् एतत् अत्र विरमामः। जयतु संस्कृतं विश्वपोषकम्। पश्यन्तु, एते विश्वविद्यालयस्य युवानः कथं संस्कृतं सरलतया वदन्ति। अकाडेमिक् पठनेन सह संस्कृतपठनं, संस्कृतकार्यं च कर्तुम् इच्छन्ति इति वयं सन्तोषेण पश्यामः। न केवलं तत्, अस्माकं बहु प्रेरणादायकम् अपि विषयः अस्ति। We are all inspired by how they want to introduce Indian knowledge systems and teaching Sanskritam on campuses.
So as members of the society and Karyakartas, we have to provide all the support to the students on campus to organize activities on Sanskritam and create activities for Sanskritam Club. छात्रेभ्यः अत्र आगतेभ्यः सर्वेषां अत्र धन्यवादाः अत्र भवन्तः Shubhashayaha cha. All the best to all of you for beginning your efforts on Campus Sanskritam on campus this fall and ahead. We will provide all the support that you need for organizing activities on your campus. And I think with all your efforts and the support of the community, Sanskritam on campuses in USA has a bright future. There are only a few of us who of the students who could make it today around to this event. Several others were moving to the campus during the fall semester beginning. So we have actually identified 16 different universities in the USA where we can start Campus Sanskritam activities, and we have leaders there to start activities there. So this is a message to all the students and parents, who are beginning college as freshmen. You also can be inspired by these students and provide your contribution towards starting Sanskritam activities and get connected to the Campus Sanskritam network. Idanim धन्यवाद समर्पणार्थं निवाम अहम आह्वयामि. नमस्ते, मम नाम निपा. विश्वविद्यालये संस्कृतपठनस्य विषये अस्माकं विचारान् श्रोतुं भवन्तः आगतवन्तः इति महान् सन्तोषः. श्रोतृभ्यः, छात्रेभ्यः, कार्यकर्तृभ्यः च धन्यवादान् संस्कृतभारत्याः युवपक्षतः समर्पयितुमिच्छामः. एवमेव अस्माकं सत्सङ्गः भवतु, अपि च युवकानां संस्कृते आसक्तिः अपि वर्धेताम् इति आशां कुर्मः. पुनः धन्यवादाः. नमस्ते, अहं यशवन्तः अस्मि. इदानीं मङ्गलश्लोकेन कार्यक्रमस्य समाप्तिः भवति. ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्तिः शान्तिः शान्तिः. पुनः मिलामः. जयतु संस्कृतं विश्वपोषकम्.